क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणम्। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणम्। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणम्। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्थाचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नम इति। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्थाचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं मिष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं मिष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं मिष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहु शत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं। वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहु शत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं। वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहु शत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचूर्णः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचूर्णः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचूर्णः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजा स्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं। वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजा स्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं। वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली। सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजा स्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सहस्रबाहुं महितं सशरं सचापं। रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं। ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सं सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सं सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नमः इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहु शत्रुघ्नो रक्तवास धनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सं सम्पदस्तत्र जायन्ते जनस्तत्र्यवशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भितकार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं। वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताजुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचूर्णः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सं सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचूर्णः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्य खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेद। सं सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं। सं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं। चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचूर्णः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणां स्वराज्यं सुकृतं यदि सुकृतं यदि ॐ नम इति। क्लीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। क्लीं कार्तवीर्या खलद्वेषी कृतवीर्यो सुतो बली सहस्रबाहुशत्रुघ्नो रक्तवासधनुर्धरः। रं रक्तगन्धो रक्तमाल्यो राजास्तुतिरभीष्टदः। द्वादशेतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र्य वशं ततः। अनायत्याशु दूरस्थं क्षेमलाभयुतप्रियं सहस्रबाहुं महितं सशरं सचापं रक्ताम्बरं विविध रक्तकिरीटभूषणं चां चोरादि दुष्टभयनां नाशमं इष्टदन्तं ध्याये नाम महाबली जृम्भित कार्तवीर्यं। यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्य स्ताचुर्नः कृतवीर्यवान्। ऐं हेहयाधिपतये स्तोत्रं सहस्रावृत्तिकारितं वाचतार्थप्रदं नृणं स्वराज्यं सुकृतं यदि ॐ नम इति।